अकारादेव निर्यान्ति समस्तान्यक्षराणि च चराचरप्रपञ्चोऽयम् ईश्वरादेव जायते। अस्य सुभाषितस्य कः अर्थः? अकारः वर्णः सर्वासां भाषाणां प्रथमः वर्णः अकारः। प्रायेण प्रथमवर्णः अकारः। अकारात् एव समस्तानि अक्षराणि निर्यान्ति। अकारात् एव समस्तानि अक्षराणि उत्पाद्यन्ते। अकारः केवलं प्रथमवर्णः न, शिशुभिः अपि प्रथम उच्चारितवर्णः अकारः। वर्णः इत्युक्ते वर्ण्यते प्रेर्यते इति वर्णः। अकारः प्रथमवर्णः। अकारः अक्षरं च। अक्षरम् इति युक्ते न क्षरति इति अक्षरम्। क्षर शब्दस्य अर्थः व्ययः इति। यत् न व्येति, यत् न क्षरति तत् अक्षरम्। विनाशरहितम् इत्यर्थः। विनाशरहितस्य एव अक्षरम् इति नाम। अतः अकारः अक्षरः, अक्षरम्। केवलम् अकारवर्णस्य प्रथमत्वं न, किन्तु अकार अक्षरात् एव अन्यानि समस्तानि अक्षराणि उत्पाद्यन्ते। सर्ववर्णानां जन्मकारणम् अकार अक्षरम्। भाषाणां वर्तमानानां विविधवर्णानां जन्म अकार अक्षरात् एव भवति। अतः एव सुभाषितं वदति अकारादेव निर्यान्ति समस्तान्यक्षराणि च इति। अकारात् समस्तानि अक्षराणि निर्यान्ति, निर्गच्छन्ति, उत्पाद्यन्ते इत्यर्थः। तद्वत् चराचरप्रपञ्चः, अयं चराचरप्रपञ्चः ईश्वरात् एव जायते। ईश्वरात् एव जायते। ईश्वरः एव अस्य चराचरप्रपञ्चस्य सृष्टिकर्ता। अतः एव ईश्वरात् जायते। यथा वर्णप्रपञ्चे अकारस्य प्रथमत्वम्, अमूल्यत्वं, स्रष्टृत्वम् अस्ति, तथा सृष्टे चराचरप्रपञ्चे ईश्वरस्य अपि प्रथमत्वं, स्रष्टृत्वम्, अमूल्यत्वम् अस्ति। अस्मिन् जगति चरवस्तुनः अचरवस्तुनः इति वस्तुद्वयं सन्ति। चरशब्देन समस्तजन्तूनाम् अभिधानं भवति। अचरशब्देन समस्तजडवस्तूनाम् अभिधानं भवति। प्रकर्षेण पञ्चभूतैः कृते अस्मिन् जगति चराणां जन्तूनाम् अचराणां जडवस्तूनां च आविर्भवनं दृश्यते। कुतः एते आगतवन्तः? अस्य जगतः सृष्टिकर्ता ईश्वरः एव। अतः
ईश्वरात् एव सर्वाणि वस्तूनि जायन्ते। ईश्वरात् एव अयं चराचरप्रपञ्चः जायते। यथा अकारात् समस्तानि अक्षराणि जायन्ते तद्वत् एव ईश्वरात् एव अयं चराचरप्रपञ्चः जायते। एतदेव अस्य सुभाषितस्य अर्थः।